श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीभगवद्यानसोपानम् अन्तर्ज्योति किमपि यमिनामञ्जनं योगदृष्टेः चिन्तारत्नं सुलभमिह नः सिद्धिमोक्षानुरूपं धीनानाथव्यसनशमणं दैवतं दैवतानां दिव्यं चक्षुश्रुतिपरिषदां दृश्यते रङ्गमध्ये वेल मंडातीत श्रुतिपरीम वेद सा मौल सव्यम प्रादुर्भूत कनक सरित सैकते हंस जुष्टे लक्ष्मी भूम्यो कर सरसी जैर्लालित रंग भर्तु पादोज प्रतिपल भावना दीर्घि चिराकार कटकुचिचारु वृत्ता काले दूत्या द्रुततर गति कालाची जानुच्छाया द्विगुण तुर्मदात्मा जङ्गां दृष्ट्वा जननपदवी जाङ्गिकत्वं जहाति कामा रामास्तिरकदलिका स्तम्भ संभावनीयं क्षौमाश्लिष्टं किमपि कमला भूमिनीलोपदानां न्यञ्चत् काञ्ची किरणरुचिरं निर्विशत् युरु युग्मं लावण्यौघद्वयमिव मतिर्मामिका रङ्गयूनः सम्प्रीणाति प्रतिकलमसौ मानसं सुजाता क्वचन समये सूढ़ निक्षिप्त विश्वा नालीकेन स्फुरितरजसा वेदसो निर्मिमाणा रम्या वर्तद्युतिसहचरी रङ्गनाथस्य नाभिः श्रीवत्सेन प्रतितविभवान् श्रीपदन्यास्सधन्यां मध्यं भावोर्मणिवररुचारञ्जितं रङ्गधाम्नः सान्द्रच्चायं तरुणतुलसी चित्रया वैजयन्त्या सन्तापं मे समयति धियश्चन्द्रिको दारहार पहितम् मिता इतरं बाहुमाजानुलम्बं प्राप्तारङ्गे शयितुरकिला प्रार्थना पारिजातं दृप्ता दृढनियमिता रश्मिभिर्भूषणानां चिन्ताहस्तिन्यनुभवति मे नयन्त्रम् साभिप्रायस्मितविकसितं चारुबिम्बाधरोष्ठं धुक्कापाया प्रणयिनि जने दूरदत्थाभिमुख्यम् कान्तं वक्त्रं कनकतिलकालङ्कृतं रङ्गभर्तुः स्वान्ते गाढं मम विलगति स्वागतो धारनेत्रं नेत्रम् स्पर्शमान्यैः कूप्या चोली वचन कुटिल कुलिष्ट मूले रत्न पीड़ा बलिते रंग भर्तु किटे राजिमिगता वृत्त चेत सो मे पादोज स्पृशति भजते रंगनाथ से झंगा ऊरुद्वंदे विलगति सनैर्वेति नाभि वक्षस्यास्ते वलति भुजोर्मा के मनीषा वक्त वहते वासना मौली बंदे कान्तोदारेरयमिह भुजैकनकङ्कणा जाकिनाङ्कैः लक्ष्मीधाम्न प्रतुलपरिगैर्लक्षिता भीतिहेतिः अग्रे किञ्चित् भुजगशयन स्वात्मनैवात्मनः सन् मध्ये रङ्गं मम च हृदये वर्तते सावरोधः रङ्गस्थाने रसिकमहिते रञ्जिता शेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लिप्तम् अक्लेशेन प्रणि दिया मारुक्षोरवस्तां भक्तिं गाढां दिशतु भगवद्ध्यानसोपानमेतत् रङ्गास्थाने रसिकमहिते रञ्जिता शेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लिप्तम् अक्लेशेन प्रणिहितदियामारुरुक्षोरवस्थां भक्तिं गाढं दिशतु भगवद्ध्यानसोपानमेतत् इति श्रीभगवध्यानसोपानं समाप्तं तार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते श्रीनिगमान्तमहादेशिकाय नमः श्रीमते श्रीरङ्गनायिकासमेत श्रीरङ्गनाथपरब्रह्मणे नमः अस्मद्गुरुभ्यो नमः